श्री गुरुभ्यो नमः। स्वागतं सर्वेभ्यः। साहित्य दर्पणस्य पाठम् अनुवर्तयामि। त्रैविध्यात् इयम् अर्थानां प्रत्येकं त्रिविधामता। इयम् नाम व्यञ्जना, प्रत्येकं त्रिविधामता। याः व्यञ्जनाः उक्ताः, त्रिविधाः व्यञ्जनाः, तासां अर्थानां त्रैविध्यकारणात् त्रैविध्यं भवति। अर्थानां नाम वाच्यलक्ष्य व्यंग्यत्वेन, अभिधा लक्षणा व्यंजना प्रतिपाद्यत्वेन त्रिरूपः भवति अर्थः। अतः सर्वाः अपि अनन्तरोक्ताः नाम इतः पूर्वम् अभिहिताः याः व्यंजनाः सन्ति त्रिविधाः त्रिप्रकाराः, तत्र तासां मध्ये वाच्यार्थस्य लक्ष्यार्थस्य व्यंग्यार्थस्य व्यंजनानां उदाहरणानि इदानीं दीयन्ते। तत्र वाच्यार्थस्य व्यञ्जना यथा कालो मधुः इत्यादि पूर्वं यत् पद्यं पठितमस्ति तत्तु वाच्यार्थस्य व्यञ्जनायाः उदाहरणं भवति। इदं पद्यं तु पूर्वं व्याख्यातमेव। लक्ष्यार्थस्य उदाहरणं भवति निःशेषच्युतचन्दनम्, एतदपि पूर्वं व्याख्यातं वर्तते। तथैव व्यङ्ग्यार्थस्य नाम व्यञ्जनाप्रतिपाद्यस्य प्रतिपाद्यार्थस्य व्यञ्जनायाः उदाहरणं भवति पश्य निश्चल निष्पन्द, एतत् पद्यं भवति। तथैव प्रकृति प्रत्ययादिव्यञ्जकत्वं तु प्रपञ्च इष्यते, अग्रे विस्तृततया प्रतिपाद्यते। इदानीं शाब्दीव्यञ्जना आर्थीव्यञ्जना इत्यादि वदेम खलु वयम्। शाब्दीव्यञ्जनायां किम् अर्थस्य किमपि स्थानं नास्ति वा, अथवा आर्थीव्यञ्जनायां शब्दस्य किमपि स्थानं नास्ति वा इति सन्देहः उदेति, तस्य परिहारं वदति एवं। शब्दबोध्यः व्यनक्त्यर्थः, शब्दोऽपि अर्थान्तराश्रयः। एकस्य व्यञ्जकत्वे तदन्यस्य सहकारिता। अर्थः शब्दबोध्यः व्यनक्ति, शब्दः अपि अर्थान्तराश्रयः। तत् एकस्य व्यञ्जकत्वे अन्यस्य सहकारिता इति समन्वयः ज्ञेयः। शाब्दीव्यञ्जनायाम् अर्थस्य स्थानं किमपि नास्त्येव इति वा, अथवा आर्थीव्यञ्जनायां शब्दस्य स्थानं किमपि नास्ति इति वा, न। परस्परं सहकारित्वेनैव तत्र अत्र व्यञ्जना व्यवहारः इति ज्ञेयम्। अर्थः नाम कश्चिदर्थः, शब्दबोध्यः शब्दप्रतिपाद्यः भवति। शब्दप्रतिपाद्यसन्नेव अर्थान्तरं व्यनक्ति, यथा संकेतकालमनसम् इत्यादौ पद्ये लीलाकमलनिमीलनरूपः वाच्यार्थः संध्यासमय संध्या एव संकेतसमयः इति स्वभिन्नमेव अर्थं व्यनक्ति। तथैव शब्दः वाचकादिः वाचक लाक्षणिक व्यञ्जक इत्यादयः शब्दाः अर्थान्तराश्रयः, अन्यार्थोपस्थापकः सन्नेव व्यनक्ति, व्यङ्ग्यार्थं प्रतिपादयति। गङ्गायां घोषः इत्यादौ गङ्गाशब्दः प्रवाहरूपतीररूपवाच्यलक्ष्यार्थभिन्नं, नाम प्रवाहरूपवाच्यार्थभिन्नं तीररूपलक्ष्यार्थभिन्नं शीतत्वपावनत्वादि अतिशयरूपमर्थं व्यनक्ति। तत् अतः तस्मात् कारणात् शब्दार्थयोः द्वयोरेव परस्परसापेक्षत्वात्
नित्यशब्दार्थसंबंधः इति उक्तमस्ति। अविनाभावसंबंधः, शब्दं विना अर्थः नास्ति, अर्थं विना शब्दः नास्ति। तर्हि शाब्दिव्यञ्जना इत्युक्ते अर्थस्य किमपि स्थानं नास्ति इति कथं भवति? न भवति। तेन परस्परसापेक्षत्वं, एकस्य शब्दस्य वा अर्थस्य वा व्यञ्जकत्वे अन्यस्य सहकारिता। शब्दस्य व्यञ्जकत्वम् इति यदि वदेम तर्हि तत्र प्राधान्येन शब्दः व्यञ्जकः भवति इति वक्तव्यम्। अर्थस्य व्यञ्जकत्वम् इति यदि वदेम तर्हि अर्थः प्रधानतया व्यञ्जकः इति ज्ञेयम्। यः प्रधानः व्यञ्जकः भवति तदितरः सहायकः भवति। साक्षात् व्यञ्जकः यत्र भवति अर्थः, तत्र शब्दः सहकारी। यत्र साक्षात् शब्दः व्यञ्जकः, तत्र अर्थस्य सहकारित्वम्। अनेन साक्षात् अर्थमूलत्वम् अर्थव्यञ्जनात्वम्, साक्षात् शब्दमूलत्वम् शाब्दव्यञ्जनात्वम् इति दर्शितम्। एवञ्च लीलाकमलनिमीलनरूप अर्थप्रतीत्यनन्तरमेव संध्याकालः संकेतकालः इति व्यङ्ग्यार्थप्रतीतेः तत्र अर्थव्यञ्जना। गङ्गायां घोषः इत्यादौ, राजति उमावल्लभः इत्यादौ च शब्दज्ञानानन्तरमेव तत्तद् व्यङ्ग्यार्थप्रतीतेः तत्र शाब्दव्यञ्जना इति व्यवस्था ज्ञेया। तदेव वृत्तौ एवं विव्रियते विश्वनाथेन, यतः शब्दो व्यञ्जकत्वेपि अर्थान्तरमपेक्षते, अर्थोऽपि शब्दं, तदेकस्य व्यञ्जकत्वे अन्यस्य सहकारिता अवश्यम् अङ्गीकरणीया। सहकारिता इत्युक्ते अप्रधानकारणमित्यर्थः। शाब्दिव्यञ्जना इत्युक्ते शब्दस्य व्यञ्जकत्वं प्रधानम्, अर्थस्य व्यञ्जकत्वम् अप्रधानं, सहकारि। तथैव उभयत्रापि अभिधादित्रयोपाधिवैशिष्ट्यात् त्रिविधो मतः। शब्दोऽपि वाचकस्तद्वल्लक्षको व्यञ्जकस्तथा। अभिधादित्रयोपाधिवैशिष्ट्यात् त्रिविधो मतः। एवम् अभिधादिवृत्तित्रयं प्रतिपाद्य शब्दस्यापि त्रैविध्यं प्रतिपादयति। अभिधादित्रयोपाधिवैशिष्ट्यात् शब्दः अपि वाचकः, तद्वत् लक्षकः, तथा व्यञ्जकः इति त्रिविधः मतः इति शब्दस्यापि त्रैविध्यं प्रतिपादयति विश्वनाथः। कथं तत् अभिधादित्रयोपाधिवैशिष्ट्यात्? अभिधादि आदि शब्देन लक्षणा व्यञ्जना च अत्र स्वीक्रियते। अभिधोपाधिको वाचकः, तत्र अभिधादि त्रयोपाधिवैशिष्ट्यात् इति यदस्ति तत्र अभिधा औपाधिकः, अभिधा एव उपाधिः यत्र, अभिधा व्यापारवान्। कीदृशः शब्दः भवति? वाचकशब्दः भवति। लक्षणोपाधिकः नाम लक्षणाव्यापारवान्, लक्षकः भवति। व्यञ्जनोपाधिकः व्यञ्जनाव्यापारवान्, व्यञ्जकः भवति इति ज्ञेयम्। तेन अभिधोपाधिको वाचकः, लक्षणोपाधिको लक्षकः, व्यञ्जनोपाधिको व्यञ्जकः इत्युक्तम्। तत्र कारिकां विवृणोमि किञ्चित्। अभिधादित्रयोपाधिवैशिष्ट्यात्, अभिधादित्रितय व्यापारविशिष्टात्, अत्र उपाधि इत्युक्ते व्यापार इत्यर्थे स्वीकरणीयम्। लक्षणाव्यञ्जनानां मध्ये एकैकविशेषणविशिष्टत्वात् शब्दः अपि वाचकः नाम वाच्यार्थप्रतिपादकः, तद्वत् लक्षकः लक्ष्यार्थप्रतिपादकः, एवमेव व्यञ्जकः व्यङ्ग्यार्थप्रतिपादकः इति त्रिविधः त्रिप्रकारकः मतः। गङ्गायां घोषमत्स्यौ स्तः इत्यादौ प्रयोगे युगपदेव वाच्यार्थलक्ष्यार्थयोः प्रतीतेः युगपत् अभिधालक्षणयोः अपि प्रवृत्तिः अङ्गीकर्तव्या। तेन एकस्यैव गङ्गाशब्दस्य वाचकत्वलक्षकत्वाङ्गीकारवत् राजति उमावल्लभः इत्यादौ नृपतिरूपवाच्यार्थस्य महादेवरूपव्यङ्ग्यार्थस्य च युगपदेव प्रतीतेः
युगपदेव अभिधा व्यंजनयोः प्रवृत्त्यङ्गीकारेण एकस्यैव उमावल्लभशब्दस्य युगपदेव वाचकत्वं व्यंजकत्वं च अङ्गीकार्यं भवति। संदर्भानुसारं तथा वक्तव्यम्। एकत्र केवलं अभिधौपाधिकवाचकः एव भवति इति न, वाचकः अपि भवति, कदाचित् अभिधा अपि औपाधिकम् उपाधिः भवति, लक्षणापि भवति एवम्। किञ्च तत्र अभिधा लक्षणा व्यञ्जना इति तिस्रः शब्दस्य शक्तयः इति यदुक्तं, तदतिरिक्ततया तात्पर्याख्यां वृत्तिमाहुः पदार्थान्वयबोधने, तात्पर्यार्थं तदर्थं च वाक्यं तद्बोधकं परे। तात्पर्याख्यां वृत्तिमाहुः परे पदार्थान्वयबोधनं तात्पर्याख्यां वृत्तिं तदर्थं तात्पर्यार्थं तद्बोधकं वाक्यं च आहुः इति अस्याः कारिकायाः अन्वयः भवति। परे परे इत्युक्ते अन्ये, अन्ये इत्यस्य भाट्टमीमांसकाः इत्यर्थः। पदार्थान्वयबोधने पदार्थानाम् अन्वयः, तस्य बोधनं, पदार्थानां नाम पदेन पदैः उपस्थापितानाम् अर्थानाम् अन्वयः नाम संसर्गः, सम्बन्धः, तस्य बोधनं ज्ञापनं तस्मिन् पदार्थान्वयबोधने। तात्पर्याख्यां वृत्तिं, वृत्तिः नाम अत्र व्यापारः, तात्पर्यवृत्तिः इति यदुच्यते, तदर्थं नाम तत्प्रतिपाद्यार्थं तात्पर्यार्थं तद्बोधकं नाम तात्पर्यार्थबोधकं वाक्यं, वाक्यं नाम पदोच्चयः, आहुः, कथयन्ति भाट्टमीमांसकाः। अभिधावृत्तिः पदानामर्थं बोधयित्वा विरमति, शब्दबुद्धिकर्मणां विरम्यव्यापाराभावः इति पुनः तस्याः उपयोगो न भवति। तदनन्तरञ्च तात्पर्याख्यावृत्तिः पदार्थान् अन्वेति इति तेषां मतमस्ति। अभिधायाः एकैकपदार्थबोधनविरमात् वाक्यार्थरूपस्य पदार्थान्वयस्य बोधिका तात्पर्यं नाम वृत्तिः। अत्र तात्पर्यवृत्तेः अङ्गीकारस्य इदमेव कारणं यत् द्वितीयवारम् अभिधा न प्रयुज्यते इति, तदर्थश्च तात्पर्यार्थः भवति। तद्बोधकं च वाक्यम् इति अभिहितान्वयवादिनां मतम्। अभिधायाः अभिधावृत्तेः एकैकपदार्थबोधनविरमात् स्वस्व अर्थं बोधयित्वा अभिधा विरमति। वाक्यार्थरूपस्य, इदानीं तात्पर्यार्थः इति यदुच्यते सः वाक्यार्थः भवति, वाक्यार्थरूपस्य नाम वाक्यबोध्यात्मकस्य पदार्थान्वयस्य बोधिका अभिधा न भवति, किन्तु तात्पर्यवृत्तिः एव। तदर्थः नाम तस्याः तात्पर्यवृत्तेः अर्थः तात्पर्यार्थः, तद्बोधकं तात्पर्यार्थबोधकं हि वाक्यम् इति अभिहितान्वयवादिनः। अभिहितान्वयवादः इत्यत्र तस्मिन् नाम्नि एव तस्य स्वरूपं निहितमस्ति, पूर्वम् अभिहितं तदनन्तरम् अन्वयः इति। अभिहितम् इत्युक्ते एकस्मिन् वाक्ये वर्तमानानां पदानां सर्वेषामपि अर्थाः अभिधावृत्त्या पूर्वम् अभिधीयन्ते, तदनन्तरमेव तेषां मध्ये परस्परम् अन्वयः भवति आकाङ्क्षायोग्यतासन्निधिवशात्। तादृशः अन्वयः यः भवति सः अभिधया न बोध्यते, किन्तु तात्पर्यवृत्त्या बोध्यते इत्येव एतेषां मतम्। भाट्टमीमांसकानाम् एतद् मतं भवति। प्राभाकरमीमांसकाः एतद् न अङ्गीकुर्वन्ति, नाम तात्पर्यार्थं न अङ्गीकुर्वन्ति, वाच्ये एव वाक्यार्थः इति तेषां मतं। यतोहि अनन्वितानाम् अर्थानां ज्ञानमेव न भवति, तेन अन्वितानामेव अर्थानां ज्ञानं भवति, तदेव वाक्यार्थः भवति, वाच्यः अपि भवति, वाच्यः भवति सैव वाक्यार्थोऽपि भवति। पूर्वम् अस्माभिः अभिहितान्वयवादः अन्विताभिधानवादश्च विस्तृततया दृष्ट एव।
एवं एतावता साहित्यदर्पणस्य द्वितीय परिच्छेदः समाप्तः। अस्य परिच्छेदस्य नाम भवति वाक्यस्वरूपनिरूपणः द्वितीय परिच्छेदः। निरूपणो नाम द्वितीय परिच्छेदः इति अस्ति। वाक्यनिरूपणादारभ्य वाक्यं पदं महावाक्यं पुनः शब्दवृत्तयः लक्षण व्यंजन अभिधा एवं सर्वमपि शब्दार्थसंबद्धाः सर्वेपि विषयाः विश्वनाथेन अस्मिन् परिच्छेदे प्रतिपादिताः सन्ति। एवं एतावता द्वितीय परिच्छेदः समाप्तः। तृतीय परिच्छेदे रसविषयः प्रतिपादितः। जानीमः वयं विश्वनाथः काव्यलक्षणनिरूपणावसरे वाक्यं रसात्मकं काव्यम् इत्युक्तवान्। काव्यलक्षणनिरूपणं यदि वयम् अवलोकयामः आलङ्कारिकाणां अन्यान्य आलङ्कारिकाणां काव्यलक्षणानि तदा सामान्यतः रसशब्दः लक्षणे बहुभिः न निविष्टः, कैश्चिदेव निविष्टः वर्तते। तत्र कारणं रसः वाच्यः न भवति, अत एव तददोषौ शब्दार्थौ सगुणावनलङ्कृते पुनः क्वापि इत्यत्र सगुणौ इत्युक्तं मम्मटाचार्येण सरसौ इति नोक्तम्। यतोहि अलङ्कारैः गुणैः निर्दुष्टशब्दार्थैः रसः अभिव्यज्यते न तु उच्यते। तर्हि विश्वनाथकविराजस्तु स्पष्टतया यत् वाक्यं रसात्मकं काव्यं, यत्र रसः नास्ति तत्र काव्यत्वमपि नास्ति। अत एव वस्तुव्यङ्ग्यः इति यत्र वर्तते वस्तुध्वनिः तत्र काव्यत्वं नास्ति इत्येव अस्य अभिप्रायः अस्माभिः द्रष्टौ वर्तते। श्वशुरुरत्र निमज्जति इत्यत्रापि रसाभासवत्तया तत्र काव्यत्वम् अङ्गीकृतमनेन न तु वस्तुध्वनिः अस्ति इति। आनन्दवर्धनः तत्र वस्तुध्वनिम् अङ्गीकरोति, परन्तु विश्वनाथः तत् न अङ्गीकरोति। तत्र रसाभासवत्तया काव्यत्वम् इति वदति। एवं सर्वत्रापि यत्र यत्र काव्यत्वं भवति तत्र सर्वत्र रसः भवेदेव, रसं विना काव्यत्वं न सङ्गच्छते इति विश्वनाथकविराजेन काव्यलक्षणं यद् निरूपितं। तत्र घटकभूतः भवति रसशब्दः, रसात्मकम् इति अस्ति खलु। रसः आत्मा यस्य, रसात्मकं काव्यं। तर्हि कः अयं रसः? रसस्य स्वरूपम् अज्ञात्वा रसात्मकं वाक्यं ज्ञातुं वयं न शक्नुमः। अत एव रसस्य स्वरूपं प्रतिपादयति तृतीये परिच्छेदे। अथ कोऽयं रस इत्युच्यते? विभावेनानुभावेन व्यक्तसञ्चारिणा तथा रसतामेति रत्यादिः स्थायीभावः सचेतसाम्। विभावेन अनुभावेन तथा सञ्चारिणा व्यक्तः सचेतसां रत्यादिः स्थायीभावः रसताम् एति इति अन्वयः। विभावानुभावव्यभिचारसंयोगात् रसनिष्पत्तिः इति भरतमुनिना यत् रससूत्रं कृतमस्ति तदेव किञ्चिदिव भिन्नप्रकारेण अनेन उक्तमस्ति, तदेव तत्र अभिप्रायभेदः नास्ति। विभावेन, विभावः द्विविधः, आलम्बनविभावः उद्दीपनविभावश्चेति। तेन आलम्बन उद्दीपनकारणद्वयेन, विभावः नाम वस्तुतः कारणं, लोके कारणमित्युच्यते, काव्ये विभाव इत्युच्यते,
पुनः अनुभावेन, अनुभावः विभावस्य कार्यम्, तेन कार्येण, तथैव संचारिणा, संचारी भावाः निर्वेदग्लानि शंकाख्याः इत्यादि ये त्रयस्त्रिंशत् भावाः उक्ताः सन्ति, तेन व्यभिचारिणा नाम संचारिणा भावेन निर्वेदादि रूप कार्य विशेषेणापि व्यक्तः, व्यक्तः इति शब्दस्य व्यञ्जनावृत्त्या प्रतिपादितः इत्यर्थः। तत्र यथा अभिदत्ते, अभिदीयते इत्यादिषु अभिधा व्यापारस्य कार्यमस्ति इति ज्ञायते, तथैव अत्र व्यक्तः इत्यत्र व्यञ्जनाव्यापारेण प्रतिपादितः इति ज्ञेयम् अस्माभिः। सचेतसां सहृदयानां रत्यादि, रत्यादिः नाम रति, हास, शोक, क्रोध, उत्साह, जुगुप्सा, भय, विस्मय, निर्वेद इत्यादि, एते रत्यादय स्थायी भावाः इत्यर्थः। स्थायी रसावस्थपर्यन्त स्थायी, यः स्थायी रसपर्यन्तं गन्तुं शक्नोति, रसावस्थां प्राप्तुं शक्नोति, तादृशः स्थायी भावः नाम वासना, भावः नाम चित्तवृत्तिः, वस्तुतः वासनारूपेण तद्भवति। रसताम् एति, रसस्वरूपतां प्राप्नोति। विभावेन नाम कारणात्मना, अनुभावेन कार्यात्मना, तत् कार्यविशेषरूप संचारिण, परस्परं मिलित्वा व्यञ्जनावृत्त्या प्रतिपादितः सामाजिकानां चेतसि वासनात्मकतया स्थितः रत्यादिः स्थायी भावः रसरूपतां प्रतिपद्यते इति अस्याः कारिकायाः अभिप्रायः वर्तते। तत्र वासना अनादिकालीना या असौ हृदि सचेतसां स्वसामग्रीं समासाद्य व्यक्तस्य सा एति रसात्मता इत्युक्तमस्ति। तथैव विभावैरनुभावैश्च सात्विकैः व्यभिचारिभिः आनीयमानस्वाद्यत्वं स्थायीभावो रसस्मृतः। परन्तु सिद्धान्तः अयमेव, स्थायीभावो रसस्मृतः, स्थायीभाव एव रसत्वं प्राप्नोति, रसरूपतां प्राप्नोति, रसरूपेण परिणमति। वासनात्मकतया नाम अतिसूक्ष्मरूपेण अवस्थितान् रत्यादीन् स्थायीभावान् विभावयति, आस्वादयोग्यतां नयति इति विभावः। इदानीं विभावानुभावव्यभिचारसंयोगाद् रसनिष्पत्तिः इत्येतत् सूत्रं यदस्ति भरतस्य, तदेव खलु एवं रीत्या विव्रियते। किञ्चित् प्रकारान्तरेण उच्यते, किन्तु आशयः स एव, तेन विभावादयः अपि वक्तव्याः, अतः तदपि प्रतिपाद्यते, विभावादयः वक्ष्यन्ते। सात्विकाश्च अनुभावस्वरूपत्वात् न प्रभुक्ताः। इदानीं सात्विकभावाः इति अष्टौ सात्विकभावाः वर्तन्ते, स्तम्भस्वेदोऽथ रोमाञ्चः इत्यादि रीत्या इत्यष्टौ सात्विकामताः इत्युक्तमस्ति। परन्तु ते सात्विकभावाः अनुभावाः एव, अनुभावे एव तेषाम् अन्तर्भावः भवति इति हेतोः तत्र पृथग् रूपेण न उक्ताः। इत्युक्ते विभावानुभावव्यभिचारसंयोगादिति उक्तं, विभावानुभावसात्विकभावव्यभिचारिभाव इति नोक्तं, सात्विकभावाः अनुभावे एव अन्तर्भवन्ति इति तत्र कारणम्। व्यक्तः, व्यक्तसञ्चारिणा तथा इति अस्ति खलु, व्यक्तः इत्युक्ते दध्यादिन्यायेन रूपान्तरपरिणतः, व्यक्तीकृत एव रसः दध्यादिन्यायेन। यथा दुग्धं किञ्चित् दधिमिश्रणेन दधिरूपेण परिणमते, पुनः क्षीररूपतां न प्राप्नोति, तथा रूपान्तरपरिणतः व्यक्तीकृतः अभिव्यक्तः एव रसः। दीपेन घट इव पूर्वसिद्धः व्यज्यते इति न। इदानीम् एकत्र घटः वर्तते, सिद्धः घटः, एकः दीपः आनीयते चेत् सः घटः व्यज्यते, प्रकाश्यते, सिद्धः एव घटः अस्माभिः द्रष्टुं शक्यते।
परंतु रसः पूर्वमेव सिद्धः न, अतः एव दध्यादि न्यायः तत्र अन्वेति। एवं विभावादयः नाम विभावानुभाव व्यभिचारिणः अग्रे प्रतिपाद्यन्ते। सात्विकभावाः स्तंभस्वेदादयः अनुभावे एव अन्तर्भवन्ति, अतः पृथक् अत्र न उक्ताः। इदानीं सात्विकभावाः इति ये उक्ताः अष्टौ सात्विकभावाः, सत्वम् इत्युक्ते नाम सत्वादेव ते जायन्ते, अत एव सात्विकभावाः इति उच्यते। भरतेनापि एतदेव उक्तं भरतमुनिना, सत्वं नाम मनःप्रभवं समाहितमनस्त्वात् उत्पद्यते। यदा मनः समाहितं वर्तते तदा तेन सत्वे निर्वृत्ताः सात्विकाः ते एव भावाः, ततः उत्पद्यमानत्वात् अश्रुपातादयोपि भावाः इति उच्यन्ते। भावसंसूचनात्मकविकाररूपाः एते, अतः अनुभावाः एव भवन्ति। द्वैरूप्यं भवति एतेषाम्, अनुभावः सात्विकभावाः इति द्विधा एतेषां स्वरूपम् उक्तमस्ति। परन्तु अनुभावे एव अन्तर्भवन्ति इति हेतोः पृथग् न उक्ता। कारिकायां व्यक्तः इति दध्यादिन्यायेन इति उक्तं खलु, दुग्धम् आम्लादियोगात् दधिरूपेण परिणम्य आत्मानं दधित्वेनैव व्यनक्ति। यदा पश्यामः वयं दधि एव तत्र दृश्यते, न तु क्षीरम्। आदिपदार्थ तथा मृत्तिका कुलालव्यापारात् घटरूपेण आत्मानं परिणम्य घटत्वेन व्यनक्ति, तथैव रूपान्तरपरिणतः अन्यस्मिन् रूपे परिणतः परिवर्तितः व्यक्तीकृतः अभिव्यक्तः एव रसः, न तु दीपेन घटः इव। तदेव उक्तं मया, एकत्र घटः अन्धकारे वर्तते परन्तु सिद्धः अस्ति घटः, दीपस्य आनयनेन घटः दृश्यते, व्यज्यते, प्रकाश्यते तावदेव। अत एव विभावानुभावव्यभिचारी संयोगात् रसनिष्पत्तिः इत्युक्तम्। तत्र निष्पद्यते रसः, घटवत् पूर्वमेव सिद्धः न भवति। अत्र आशयः एवमेव ज्ञेयः, यथा दुग्धम् आम्लयोगात् दधिरूपेण परिणम्य आत्मानं दधित्वेनैव व्यनक्ति, यथा वा मृत्तिका कुलालव्यापारवत् घटरूपेण परिणम्य आत्मानं घटरूपेण व्यनक्ति, तथा विभावादयः अपि काव्यगत वाग्भङ्गीयोगात् रूपान्तरेण नाम निरतिशय सुखमय ज्ञानत्वेन परिणतः सन् आत्मनैव आत्मना रसत्वेन व्यक्तीकृतः रसः। तदा विभावरूपेण तन्न भवति, अनुभावरूपेणापि न भवति, व्यभिचारिरूपेणापि न भवति, स्थायीरूपेणापि न भवति, रसरूपेण परिणमते। अत एव विभावादिपदस्य तत्तज्ञानत्वेन तत्र लक्षणा सूचिता वर्तते। रसः दीपेन घटैव पूर्वसिद्धः न व्यज्यते इति अत्र तात्पर्यं ज्ञेयम्। तत्र लोचनकाराणां मतं प्रतिपादयति, तदुक्तं लोचनकारैः। रसाः प्रतीयन्ते इति तु ओदनं पचतीतिवद् व्यवहारः इति, नाम रसः ज्ञानरूपः इत्यत्र प्राचामपि मतं सम्मतं वर्तते इति वक्तुम् अभिनवगुप्तपादानाम् अत्र अभिप्रायः अत्र प्रतिपादितः विश्वनाथेन। लोचनकाराः अभिनवगुप्तपादाः, ध्वन्यालोकस्य लोचनव्याख्यानं यैः लिखितम्। रसाः प्रतीयन्ते नाम शृङ्गारादयः ज्ञायन्ते इति प्रयोगः यः वर्तते, सः प्रयोगः ओदनं पचति इति वत् व्यवहारः
पाकसंपर्केण रूपांतरतया परिणतानां तंडुलानां ओदनमिति संज्ञा। तथा प्रतीति संबंधेन सामाजिक वासना रूपाणां रत्यादीनां रसव्यपदेशार्हत्वेपि सामाजिक वासनायाः रत्यादयः प्रतीयन्ते इति अनभिधाय रसाः प्रतीयन्ते इति व्यवहारः उपचारेण भवति। तस्य निदानभूतायाः सहृदय सभ्यादि उपकृतायाः विभावादि सामग्र्याः लोकोत्तरत्वात् रसाः प्रतीयन्ते इति ओदनं पचति इति वद् व्यवहारः भवति। प्रतीयमान एव हि रसः इत्यस्य अभिप्रायः एवं भवति। अत्र रत्यादि पदोपादानादेव स्थायित्वे प्राप्ते, पुनः स्थायि पदोपादानं रत्यादीनामपि रसांतरेषु अस्थायित्व प्रतिपादनार्थम्। तत्र रत्यादिः स्थायी भावः इति वक्तव्यस्य रसतामेति रत्यादिः स्थायी भावः सचेतसाम् इत्युक्तम्। कारिकायां रत्यादि पदोपादानात् नाम रति प्रभृति पदग्रहणं तत्र वर्तते एव। रत्यादिः स्थायी भावः इति अस्ति, रतिशब्दस्य ग्रहणानन्तरं पुनः स्थायी भाव इति वक्तव्यस्य का आवश्यकता अस्ति वा इति अत्र सन्दर्भः प्रश्नः उत्थितः अस्मिन् सन्दर्भे। इदानीं रतिः इत्युक्ते स्थायी भावः इति सर्वैः ज्ञायते, तेन रत्यादिः स्थायी भावः इति किमर्थं वक्तव्यं? रतिशब्दस्य ग्रहणेनैव गतार्थत्वे सति स्थायी भावः इति पुनः वक्तव्यस्य किं कारणम् इति प्रश्नः उत्थितः वर्तते। तथापि तादृशशब्दग्रहणं किमर्थम् इति विश्वनाथः तत्र स्पष्टीकरणं ददाति। रत्यादि पदोपादानादेव स्थायित्वे प्राप्ते, पुनः स्थायि पदोपादानं रत्यादीनामपि रसांतरेषु अस्थायित्व प्रतिपादनार्थम्। वयं सर्वे किं जानीमः? रतिः नाम स्थायी भावः इत्येतावदेव जानीमः। नाम स्थायी भावत्वं विना अन्यत् स्वरूपं तस्य न सम्भवति इत्येव सर्वेषां मनसि भवति। किन्तु रत्यादि स्थायी भावानामपि क्वचित् व्यभिचारित्वं सम्भवति, सचत्वं सम्भवति इत्येतदेव तत्र कारणम्। हासक्रोधादयः, हास्य रौद्र रसस्थायीभूताः हासक्रोधादयः ये भवन्ति, शृङ्गारवीरादौ नाम रतिस्थायीभावात्मके शृङ्गारे उत्साहस्थायीभावात्मके वीरे च व्यभिचारिणः भवन्ति, न तु स्थायी। ततः हासक्रोधादयः शृङ्गारवीरादौ व्यभिचारिणः एव, रसावस्थः परं भावः स्थायितां प्रतिपद्यते इत्युक्तमस्ति। रसांतरे स्थायित्वाभावः उक्तं प्रतिपादितम् अस्ति अन्यस्मिन् रसे। इदानीं शृङ्गाररसे रतिः स्थायीभावः भवति, परन्तु अन्यस्मिन् रसे वीरादिरसेषु रतिः व्यभिचारी भवति, सञ्चारिभावः इति उच्यते। रसावस्थः परं भावः एव स्थायितां प्रतिपद्यते। रसावस्थः, रसावस्थः इत्युक्ते उत्तरकाले रसावस्था एव भवति, उत्तरकालं रस एव अवस्था यस्य सः रसावस्थां विना अन्याम् अवस्थां न प्राप्नोति। परं नाम केवलं तादृशः एव भावः रतिः, हासः, शोकः, क्रोधः इत्यादयः स्थायीभावाः स्थायिनः इति उच्यन्ते। रसपर्यन्तं गत्वा रसरूपेण परिणमयितुं ये शक्नुवन्ति भावाः ते एव स्थायीभावाः। केवलं व्यभिचारिभावात् आगच्छन्ति गच्छन्ति आगच्छन्ति गच्छन्ति इति चेत् ते व्यभिचारिणः इत्येव परिगण्यन्ते, न तु स्थायीभावत्वेन। एवं स्थायितां प्रतिपद्यते, स्थायित्वं प्राप्नुवन्ति सर्वे रत्यादयः भावाः स्थायिनः एव भवन्ति इति न, अपि तु यो हि भावः नितान्तं रसावस्थः स एव स्थायी इति उच्यते। रसरूपेण यः भावः न परिणमते सः स्थायीभावः इति नोच्यते, किन्तु सञ्चारिभावः भवति।
रसावस्थां यः प्राप्नोति स्थायी भावः रत्यादिः सः स्थायी भावः इति उच्यते। अधिरुह्य पराम काष्ठां क्रोधो रौद्रात्मतां गतः इति अस्ति। पराम काष्ठां क्रोधः यदा प्राप्नोति तदा रौद्ररसत्वेन परिणमते, तदा क्रोधः तत्र स्थायी भावः। रसावस्थां प्राप्नोति एव स्थायी भावः, एतावानेव सिद्धान्तः वर्तते अत्र। इदानीं पृथक् पृथक् प्रतीयमानाः विभावादय कथं रसाभिव्यञ्जकाः इति कश्चन सन्देहः भवति। इदानीं शकुन्तला दुष्यन्तयोर्मध्ये शकुन्तला दुष्यन्तगतरतेः विभावः भवति, तथैव शकुन्तलागतरतेः विभावः भवति दुष्यन्तः, दुष्यन्तगतरतेः विभावः भवति शकुन्तला, आलम्बनविभावः। तथैव अनुभावाः व्यभिचारिभावाः पृथक् पृथक् प्रतीयन्ते खलु। व्यक्तिश्च स्थायिनः तत्तद्विषये वैशिष्ट्यमेव, अविभावितः न अनुभाव्यते। अविभावितः नाम विभावः, विभावः यः भवति सः विभावितश्चेदेव तदनु अनुभावितः भवति, नो चेत् न। अननुभावितः न व्यभिचर्यते। एवम् एकैकस्यापि तत्र सम्बन्धः भवति, पूर्वं विभाव्यते तदनन्तरम् अनुभाव्यते तदनन्तरं व्यभिचर्यते। एवं प्रथमं यदि न विभाव्यते तर्हि न अनुभाव्यते, न अनुभाव्यते चेत् न व्यभिचर्यते। एवं यथा बीजस्य धरणीसम्बन्धात् शिथिलावयवत्वे अङ्कुरादयः क्रश भवन्ति, तथैव स्थायिनः अपि उक्ताः अवस्थाः भवन्ति। विभावा अनुभावाश्च सात्विका व्यभिचारिणः प्रतीयमानाः प्रथमं खण्डशो यान्ति अखण्डता इत्युक्तमस्ति। एवं स्थायी भावः रसः भवति, तर्हि रसस्वरूपं निरूपणीयं, पुनः रसस्य आस्वादनप्रकारः कः इत्यपि वक्तव्यं भवति, तत्सर्वमपि विश्वनाथः निरूपयति। अस्य स्वरूपकथनगर्भम् आस्वादनप्रकारः कथ्यते, स्वरूपकथनं पूर्वं क्रियते तदनन्तरम् आस्वादनप्रकारः अपि कथ्यते। सत्त्वोद्रेकात् अखण्ड स्वप्रकाशानन्दचिन्मय वेद्यान्तरस्पर्शशून्यः ब्रह्मास्वादसहोरः लोकोत्तरचमत्कारप्राणः कैश्चित् प्रमातृभिः स्वाकारवदभिन्नत्वेन अयमास्वाद्यते रसः इति कारिकायां रसस्य स्वरूपप्रकारः निरूपितः। सत्त्वोद्रेकात् अखण्डस्वप्रकाशानन्दचिन्मयः वेद्यान्तरस्पर्शशून्यः ब्रह्मास्वादसहोदरः लोकोत्तरचमत्कारप्राणः कैश्चित् प्रमातृभिः स्वाकारवत् अभिन्नत्वेन अयं रसः आस्वाद्यते इति कारिकयोः अन्वयः वक्तव्यः। तत्र प्रथमः शब्दः भवति सत्त्वोद्रेकात्। सत्त्वम् एकः गुणः, सत्त्वगुणः रजोगुणः तमोगुणः इति गुणानां त्रैविध्यम् उक्तमस्ति। अपि च अस्य जगतः आधारभूताः सन्ति एते गुणाः। रजः रजोभिन्नः तमोभिन्नश्च भवति सत्त्वम्, तस्य गुणस्य उद्रेकात् तादृशमधुरकाव्यश्रवणेन आविर्भावात् अखण्डस्वप्रकाशानन्दचिन्मयः। अखण्डः नाम विभावादि समूहालम्बनत्वात् एकः, न तु तत्तद्विषयभेदेन भिन्नभिन्न विभावः भिन्नः अनुभावः भिन्नभिन्नरूपेण तत्र प्रतीतिः न भवति, अखण्डरूपेण प्रतीतिर्भवति। स्वप्रकाशः स्वेन नाम आत्मना एव प्रकाशते इति स्वप्रकाशः, ज्ञानान्तरप्रकाशः नास्ति,
तस्य प्रकाशने अन्यस्य कारणत्वं नास्ति इति अत्र तात्पर्यं ज्ञेयम्। आनंद चिन्मय आमोद ज्ञान स्वरूपः वेद्यांतर स्पर्श शून्य वेद्यांतरस्य नाम अन्य ज्ञेय पदार्थस्य यतो हि अस्मान् परितः ज्ञेय वस्तूनि बहूनि भवन्ति किन्तु रसास्वाद संदर्भे वेद्यांतरस्य स्पर्शेण शून्यः भवति अन्यत् किमपि न ज्ञायते अस्माभिः मम पुरतः किमस्ति मम पार्श्वे किमस्ति मम पृष्ठतः किमस्ति किमपि न ज्ञायते एतदेव खलु विगलित वेद्यांतरम् आनंदम् इति ममटाचार्येण उक्तम् तेन वेद्यांतरस्य अन्य ज्ञेय पदार्थस्य स्पर्शेण संपर्केण शून्यः रहितः तादृश कोपि अनुभवः तत्र न जायते। ब्रह्मास्वाद सहोदरः ब्रह्मास्वादस्य नाम ब्रह्मज्ञानस्य सहोदरः सहोदरः इत्यत्र समानः इत्यपि कैश्चिदुच्यते किञ्चिदूनः इत्यपि कैश्चिदुच्यते। लोकोत्तर चमत्कार प्राणः लोकोत्तरः नाम अलौकिकः इत्यर्थः लोकसामान्यः न चमत्कारः नाम विस्मयजनकः विस्मयः एव प्राणः जीवनः रसे सारश्चमत्कारः इति उक्तमस्ति तत्र चमत्कारः नास्ति चेत् रसास्वादः न शक्यते एव तेन रसास् चमत्कार एव प्राणः चमत्कार प्राणः जीवनः कैश्चित् नाम कियद्भिः पुण्यशालिभिः प्रमातृभिः ज्ञातृजनैः प्रमातारः ज्ञातारः स्वाकारवत् निजशरीरवत् अभिन्नत्वेन एकत्वेन अयं रसः आस्वाद्यते अनुभूयते यथा वस्तुतः भिन्नामपि देहात्मानौ अभेदेन प्रतीयेते। इदानीं मम शरीरमस्ति तत्र आत्मा अस्ति परन्तु आत्मा पृथक् न दृश्यते केवलं शरीरं दृश्यते शरीरे एव आत्मा निहितः वर्तते अतः देहात्मनोः अभेद एव दृश्यते भासते प्रतीयते। तथैव नायकादीनां नायिकादिगतरत्यादितः स्वस्वरत्यादिः आश्रयभेदेन भिन्नोऽपि काव्यसामर्थ्यादिभिन्नत्वेन सामाजिकैः प्रतीयते अभिन्नत्वेन काव्यसामर्थ्यात् अभिन्नत्वेन प्रतीयते न तु भिन्नत्वेन। अभिन्नाकारः स्वाकारवत् अभिन्नत्वेन अयम् आस्वाद्यते रसः इत्युक्तम् अतैव। इदानीं वृत्तौ एतद् विवृणोति रजस्तमोभ्याम् अस्पृष्टं मनः सत्त्वमिहोच्यते सत्त्वगुणस्य उद्रेकः यदा भवति तदा एव रसास्वादः भवति इति यदुक्तम्। सत्त्वं नाम किम् इति अत्र व्याख्यातम् रजस्तमोभ्याम् अस्पृष्टं रजोगुणस्य तमोगुणस्य च स्पर्शः अपि न भवति प्रभावस्तु दूरे एव तादृशं सत्त्वम् इह उच्यते रसास्वादे सत्त्वगुणस्य उद्रेकः इत्युक्ते तत्र रजोगुणस्य तमोगुणस्य च अत्यन्तं न्यूनत्वम् अस्पृष्टम् इतिवत् अकिञ्चित्करत्वं तत्र तयोः प्रभावः कोऽपि न भवत्येव इत्युक्तप्रकारः बाह्यमेयविमुखतापादकः कश्चन अन्तरोधर्मः सत्त्वम्। एवं रूपेण रजस्तमोभ्याम् अस्पृष्टं मनस्सत्त्वमिहोच्यते इति यदुक्तं स्वरूपं तस्य बाह्यमेयविमुखतापादकः बाह्यमेयानि नाम बहिः बहिर्वृत्तिज्ञेयवस्तूनि घटपटादीनि तेभ्यः विमुखतापादकः चित्तवृत्तेः निवृत्तिजनकः। इदानीम् अस्माकं पुरतः बहूनि वस्तूनि भवन्ति पुस्तकानि भवन्ति घटादयः भवन्ति पटादीनि पटादयः भवन्ति सर्वेपि सर्वाणि अपि वस्तूनि भवन्ति अन्यस्मिन् सन्दर्भे तेषु वस्तुषु अस्माकम् अवधानं गच्छति वयं पश्यामः
अत्र अयम घटः अस्ति इति जानीमः, अयम पटः इति जानीमः, एवं सर्वं जानीमः। परन्तु यदा रसः आस्वाद्यते काव्ये, रसास्वादावसरे बाह्यमेयवस्तूनि यानि सन्ति घटपटादीनि, तेषां सर्वथा ज्ञानं न भवति, सहृदयस्य मनः तत्र न गच्छत्येव। एवं चित्तवृत्तेः नाम घटपटेभ्य घटपटादिभ्यः चित्तवृत्तेः निवृत्तिजनकः कश्चन आन्तरः धर्मः, प्रत्यक्षतः परिचाययितुम् अशक्तः अशक्यः कश्चन आन्तरः अन्तःकरणवृत्तिः गुणः सत्त्वम् इत्युच्यते। तस्य सत्त्वस्य तस्य उद्रेको रजस्तमसि अभिभूय आविर्भावः इत्युक्तं वृत्तम्। तस्य नाम सत्त्वस्य उद्रेकः, रजस्तमसोः अभिभूय, अभिभूय इत्युक्ते पादाघातः यदि क्रियते तर्हि अधः गच्छति खलु, तथा अभिभूय आविर्भावः, सर्वमपि तिरस्कृत्य स्वयमेव प्रकटनं सत्त्वगुणेन क्रियते। अस्मिन् प्रकरणे तत्र च हेतुः तथाविध अलौकिक काव्यार्थ परिशीलनम्। एवं जायते चेत् तत्र किं कारणं तर्हि एतादृश रसास्वादे हेतुर्भवति तथाविध अलौकिक काव्यार्थ परिशीलनम्। तथाविधः नाम तादृशः, अलौकिकः नाम लोकोत्तर काव्यार्थ परिशीलनम्, काव्यगत विभावादि अर्थानुसंधानम्। रसास्वाद हेतुभूत सत्वोद्रेकं प्रति तदानीं अन्यः हेतुः यः कोऽपि न भवति। एवं कारिकायां यद् ये विषयाः उक्ताः तेषु केचन विषयाः अस्माभिः इदानीं दृष्टाः। पुनः अखण्डः इत्यादि शब्दानां तात्पर्यं ज्ञेयमस्ति।